ॐ शैलपुत्रये नमः। हिमाद्रिकन्या हिमनिभां शुभ्रवस्त्रां त्रिलोचनां वृषारूढां द्विभुजां च शूलं वरदमेव च अक्षमालां कमण्डलुं धारयन्तीं कराम्बुजैः शान्तस्वरूपां शैलेन्द्रप्रभां ध्यायामि शङ्करप्रियाम्। ॐ ब्रह्मचारिण्यै नमः। जटाजूटसमायुक्तां कपर्दविराजितां दधतीं करपद्माभ्यामक्षमालां कमण्डलूं तपस्वरूपां तेजस्वीं वरदाभयधारिणीं ध्यायामि ब्रह्मचारिणीं मोक्षदां भक्तवत्सलाम्। ॐ चन्द्रघण्टायै नमः। चन्द्रकोटिसमप्रभां चन्द्रघण्टा विभूषितां सिंहारूढां दशभुजां खड्गशूलादिधारिणीं घण्टानादेन संहर्त्रीं दैत्यदर्पविनाशिनीं ध्यायामि चन्द्रघण्टां तां भक्तानां शुभदायिनीम्। ॐ कुष्माण्डायै नमः। सूर्यमण्डलमध्यस्थां स्वर्णाभां तेजसां निधिम् अष्टभुजां कमलस्थां दधतीं शक्त्यायुधानि च हास्यमूर्तिं जगद्धात्रीं कूष्माण्डां शरणं गता ध्यायामि सर्वसिद्ध्यर्थं सा नो दुःखहरा भवेत्। ॐ स्कन्दमात्रे नमः। सिंहासनगतां देवी पद्महस्तां चतुर्भुजां स्कन्दं वक्षस्थलारूढा धारयन्तीं मनोहरं शुभ्रवर्णां शान्तमूर्तिं ध्यायामि स्कन्दमातरं या ददाति मुक्तिं भक्तेभ्यः सा मे शर्म यच्छतु। ॐ कात्यायन्यै नमः। सिंहस्थां चतुर्भुजां खड्गशक्तिदा पद्मधरां वरदाभयहस्तां च श्यामवर्णां सुलोचनां रक्ताम्बरां रक्तपुष्पैरलङ्कृतां मनोहरं ध्यायामि कात्यायनीं दैत्यदर्पविनाशिनीम्। ॐ महागौर्यै नमः। एकवेणीं करालास्यां नीलवर्णां चतुर्भुजां खड्गवद्राभयवरदां घोरदुष्टां भयानकां गर्दभस्थां मुण्डमालां धारयन्तीं करालिनीं ध्यायामि कालरात्रिं तां सर्वभीतिविनाशिनीम्। ॐ महागौर्यै नमः। श्वेतवर्णां चतुर्भुजां श्वेतपुष्पैरलङ्कृतां त्रिशूलरमरुवरदाभयधरां शान्तमूर्तिं वृषारूढां सुमध्यां च ध्यायामि शुभदायिनी या गौरी शङ्करार्धाङ्गी सा मे वितरतु वाञ्छितम्।